श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं पञ्चषष्टितमः सर्गः। ततोक्तस्तु निर्भत्स्य कुम्भकर्णो महोदरम् अब्रवीत् राक्षसश्रेष्ठं भ्रातरं रावणं ततः सोऽहं तव भयं घोरम् अवधातस्य दुरात्मनः रामस्याद्य प्रमाजामि निर्वैरो हि सुखी भव। गर्जन्ति न वृता शूरा निर्जला इव तो यदा पश्य सम्पद्यमानं तु गर्जितं युधि कर्मणा नमर्षयन्ति चात्मानं सम्भावयितुमात्मना अदर्शयित्वा शूरास्तु कर्म कुर्वन्ति दुष्करम्। विक्लवानं ह्यबुद्धीनां राज्ञां पण्डितमानिनां रोचते त्वद्वचो नित्यं कथ्यमानं महोदर युद्धे का पुरुषैर्नित्यं भवद्भिप्रियवादिभिः राजानम् अनुगच्छद्भिः सर्वं कृत्यं विनाशितं राजशेषा कृता लङ्का क्षीणकोशो बलं हतं राजानमिममासाद्य सुहृत् अमित्रकम् एष निर्याम्यहं युद्धं युध्यतः शत्रु निर्जये दुर्नयं भवतामद्य समीकर्तुं महाहवे। एवमुक्तवतो वाक्यं कुम्भकर्णस्य धीमतः प्रत्युवाच ततो वाक्यं प्रहसन् राक्षसाधिपः महोदरोऽयं रामातु परित्रस्तो न संशयः न हि रोचयते तात युद्धं युद्धविशारद कश्चिन्मे त्वत्समो नास्ति सौहृदेन बलेन च गच्छ शत्रुवदाय त्वं कुम्भकर्ण जयाय च शयान शत्रुनाशार्थं भवान् सम्बोधितो मया अयं हि कालसुमहान् राक्षसानामरिन्दम सङ्गच्छ शूलमादाय पाशहस्त इवान्तकः वानरान् राजपुत्रौ च भक्षयादित्य तेजसौ समालोक्य तु ते रूपं विद्रविष्यन्ति वानराः रामलक्ष्मणयोश्चापि हृदये प्रस्फुटिष्यतः। एवमुक्त्वा महातेजा कुम्भकर्णं महाबलं पुनर्जातमिवात्मानं मेने राक्षसपुङ्गवः कुम्भकर्णबलाभिज्ञो जानन्स्तस्य पराक्रमं बभूव मुदितो राजा शशाङ्क इव निर्मलः। इत्येवमुक्तः संहृष्टो निर्जगाम महाबलः राज्ञस्तु वचनं श्रुत्वा योद्धुमुद्युक्तवांस्तदा आददे निशितं शूलं वेगच्छत्रुनिबर्हणः सर्वं कालाय सन्दीप्तं तप्तकाञ्चनभूषणम् इन्द्राशनिसमप्रख्यं वज्रप्रतिमसगौरवं देवदानवगन्धर्वं यक्षपन्नागसूदनं रक्तामाल्यमहादामं स्वतश्चोद्रत पावकम् आदाय विपुलं शूलं शत्रुशोणितरञ्जितं कुम्भकर्णो महातेज रावणं वाक्यमब्रवीत् गमिष्याभ्यहकमेकाकी तिष्ठत्विव बलं महत् अद्य तान् क्षुद्धित क्रुद्धो भक्षयिष्यामि वानरान् कुम्भकर्णवच श्रुत्वा रावणो वाक्यमब्रवीत् सैन्यैः परिवृतो गच्छ शूलमुद्गरपाणिभिः वानरा हि महात्मानः शूरा सुक्रवसायिनः सुव्यवसायिनः वानरा हि महात्मानः शूरा सुव्यवसायिनः एकाकिनं प्रमत्तं वा नयेयुर्दशनैः क्षयं तस्मात् परमदुर्दर्शः सैन्यैः परिवृतो व्रज रक्षसामहितं सर्वं शत्रुपक्षं निषूदय आतासनात्
समुत्पत्य स्रजजं गणिकृतान्तराम् अबबन्ध महाते आबबन्ध महातेजा कुम्भकर्णस्य रावण अङ्गदान्यङ्गुली वेष्टन् वराण्याभरणानि च हारं च शशिसङ्काशम् आबबन्ध महात्मनः दिव्यानि च सुगन्धीनि माल्यदामानि रावण गात्रेषु सञ्जयामास श्रोत्रयोश्वास्य कुण्डले काञ्चनाङ्गदगेयूरन् केयूरन् निष्काभरणभूषितः कुम्भकर्णो बृहत्कर्णः सुहृतो ग्रीक् सुकु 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 सुहृतोग्री रिवाम्बौ श्रेणी सूत्रेण महता मेचकेन विराजता अमृतोत्पादनेन दो भुजङ्गेनेव मन्दरः स काञ्चनं भारसहं निवातं विद्युत्प्रतं विद्युत्प्रभं दीप्तमिवात्मभावास आबध्यमानः कवचं रराज सन्ध्याभ्रसंवीत इवाद्रिराजः सर्वाभरण सर्वाङ्गः शूलपाणिः स राक्षसः त्रिविक्रमकृतोत्साहो नारायण इवा बभौ भ्रातरं सम्परिष्वज्य कृत्वा चापि प्रदक्षिणं प्रणम्य शिरसा तस्मै प्रतस्थेत् स महाबलः निष्पतन्तं महाकायं महानादं महाबलं तदा तमाशीर्भिः प्रशस्ताभिः प्रेषयामास रावणः शङ्खदुन्दुभिर्निर्घोषैः सैन्यैश्चापि वरायुधैः तं गजैश्व तुरङ्गैश्च स्यन्दनैश्चाम्बुदस्वनैः अनुजग्मुर्मात्मानो रतिनो रतिनां वरम् सर्पैरुष्ट्रै करैश्चैव सिंहद्विपमृगै द्विज मृगद्विजैः अनुजग्मुश्च तं घोरं कुम्भकर्णं महाबलं सपुष्पवर्षैरवकीर्ण कीर्यमाणो धृतातपत्र शितशूलपाणिः महोत्कटशोणितगन्धमत्तो विनीर्य यौवा दानवदेव शत्रुः पदातयश्च बहवो महासारा महाबलः अन्वयूराक्षसा भीमा भीमाक्षा शस्त्रपाणयः रक्ताक्षा व्यामा नीलाञ्जनचयोपमाः शूलानुद्यम्य खड्गाश निशिताश परश्वगान् भिन्दिपालाश परिदान् गदाश मुसलानि च तालस्कन्दाश विपुलान् क्षेपनीयान् दुरासनान् अतान्यद्वपुरादाय दारुणं घोरदर्शनं निष्पपात महातेज कुम्भकर्णो महाबलः धनुशतपरिणाहः सषट्शतसमुच्छ्रितः रौद्रै शकट चक्राक्षो महापर्वतसन्निभः सन्निपत्य च रक्षांसि दुग्धशैलोपमो महान् कुम्भकर्णो महावक्त्र प्रहसन्निदमब्रवीत् अद्य वानरमुख्यानां तानि यूतानि भागशः निर्दहिष्यामि संक्रुद्धः पतङ्गानिव पावकः नापराध्यान्ति ये मे कामं वानराग्वनचारिणः जातिस्तमद्विधानं विधानां सा पुरोद्यानविभूषणं पुररुरोधस्य मूलं तु राघवसः लक्ष्मणः अते तस्मिन् हतं सर्वं तं वदिष्यामि संयुगे
एवं तस्य ब्रुवाणस्य कुम्भकर्णस्य रक्षसः नादं चक्रुर्महाघोरं कम्पयन्त इवार्णवं तस्य निष्पत तत्सूर्णं कुम्भकर्णस्य धीमतः बभूवुर्घोररूपाणि निमित्तानि समन्ततः उल्काशनियुता मेघा बभूवुर्गर्द मारुणाः ससागरवनाच्चैव वसुधासमकम् कम्पत घोररूपा शिवा नेदुः जज्वालकवच कवलैर्मुखैः मण्डलान्यपत पसंव्यानि भवन्दुश्च विहङ्गमा निष्पपात च गृध्रोऽस्य शूले वै पति गच्छतः प्रास्फुरन्नयनं चास्य सव्यो बाहुरकम्पत निष्पपात तदा च चोल्का ज्वलन्ती भीमनिस्वना आदित्यो निष्प्रभशासीन्न वाति च सुको निलः अचिन्तयन् महा महोत्पातानुदितान् रोहमर्षणान् निर्ययौ कुम्भकर्णस्तु कृतान्तव तबलचोदितः सलङ्घयित्वा प्राकारं पद्भ्यां पर्वतसन्निभः सददर्श धनप्रज्ञं वानरानीकमुद्भुत् उद्भुतं ते दृष्ट्वा राक्षसश्रेष्ठं वानरा पर्वतोपमं वायुनुन्ना इव घणा ययुः सर्वाणि शस्तदा तद्वानरानीकमतिप्रचण्डं दिशो द्रवद्भिन्नमिवा ब्रजालं स कुम्भकर्णः समवेक्ष्य हर्षान् ननाद भूयो घनवद्धनाभः ते तस्य घोरं निनदं निशम्य यथा निनादं दिवि वारिदस्य पेतुर्धरण्यां बभवः प्लवङ्गा निकृत्तमूला इव शालवृक्षा विपुलपरिद्ध परिघवांस कुम्भकर्णो रिपुनिधनाय विनिस्पृतो महात्मा कपिगणभयमाददत्सुभीमं प्रभुरिव किङ्करदण्डवान् युगान्ते इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चषष्टितमः सर्गः।